ॐ ॐ ॐ। अथ न्यासः। ॐ अस्य श्री न्यासमहामन्त्रस्य मार्कण्डेय ऋषिः, अनुष्टुप् छन्दः, महाकाली महालक्ष्मी महासरस्वत्यो देवता। ॐ ह्रीं श्रीं क्लीं बीजानि इष्टार्थसिद्ध्यर्थे जपे विनियोगः। ॐ पादयोः वाराह्यै नमः। ॐ जङ्घयोः ब्रह्माण्यै नमः। ॐ ऊर्वोः रुद्राण्यै नमः। ॐ नितम्बे नारसिंह्यै नमः। ॐ नाभौ चामुण्डायै नमः। ॐ जडहे पार्वत्यै नमः। ॐ उरसी शिवधूत्यै नमः। ॐ वामभुजे माहेश्वर्यै नमः। ॐ दक्षिणभुजे वैष्णव्यै नमः। ॐ वामकक्षे काल्यै नमः। ॐ दक्षिणकक्षे रक्तदन्तिकायै नमः। ॐ हृदये शिवायै नमः। ॐ कण्ठे माहेन्द्र्यै नमः। ॐ मुखे कात्यायन्यै नमः। ॐ शिरसि वाराह्यै नमः। ॐ पृष्ठे सदाक्ष्यै नमः। ॐ भूमौ शाकम्भर्यै नमः। ॐ अन्तरीक्षे कौशिक्यै नमः। ॐ सर्वाङ्गेषु श्रीचण्डिकायै नमः। ॐ विन्यसेन्मूर्धनि कामाक्षीं दुर्गां देवीं ललाटके, भ्रुवोर्मध्ये भद्रकालीं, चक्षुर्मध्ये महेश्वरीं, वाराहीं नासिकायां च कौमारी ओष्ठयोर्न्यसेद्, दन्तेषु नारसिंहीं च जिह्वायां चण्डिकां न्यसेद्, श्रोत्रद्वये न्यसेद् गौरीं, कण्ठमध्ये तु वैष्णवीं, हृदये च महालक्ष्मीं, स्तनमध्ये तु पार्वतीं, वक्षस्थले भगवतीं, बाहुमूले तु शाम्भवीं, बाहुमध्ये भद्रकालीं, अङ्गुलीषु च मालिनीं, ब्राह्मणीं नाभिमध्ये तु कडिमध्ये तु यक्षिणीं, जङ्घाद्वये तथा गौरीं, जानुमध्ये तु शाङ्गरीं, गुल्फद्वये च मादङ्गीं, विजयां पादयोस्तथा, चामुण्डां रोमकूपेषु चर्मादिषु च भैरवीं, रुधिरादिषु चेन्द्राणीं, पुष्टाङ्गीं सर्वसन्धिषु, सर्वाङ्गेषु च वाग्देवीं, पृष्ठे ज्येष्ठां न्यसेत्क्रमाद् इति न्यासः। ॐ नमः चण्डिकायै नमः।